दशकं 66. उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगात वाममिव गगनगतं मुनिनिवहं श्रावयितुं जगितकुकुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्बलस्य विश्वास्यम् आकर्ण्यते प्रतीपा वाणी मेणी दृशः परं दीनाः मामा करुणा सिन्धो परित्यजेतति चिरं विलुस्ताः तासां हृदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसत्सुन्दर यमुना तटान्तवेतेषु गोपीजनोत्तरीयैः आपादितः संस्तरो न्यषीदस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुली च कृशे वासोहरणदिने यत् वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवशस्वान्तानां कान्तसुब्रुवामददाः कन्दलितगर्मलेशं कुन्दमृदुस्मेरवक्त्रपातोजं नन्दसुतत्वां त्रिजगत्सुन्दरम् उपगूह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदं राधातुङ्गपयोधर साधु परीरम्प लोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान् श्रीहरये नमः नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।